ॐ नमो भगवते वासुदेवाय। अथ षष्ठोऽध्यायः। ऋषिरुवाच इति तासां स्वशक्तीनां सतीनाम समेत्य सः प्रसुप्तलोकतन्त्राणां निशाम्य गतिमीश्वरः कालसंज्ञां तदा देवीं बिभ्रच्छक्तिमुरुक्रमः त्रयोविंशतितत्त्वानां गणं युगपदाविशत् सोऽनुप्रविष्टो भगवांश्चेष्टारूपेण तं गणं भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रबुद्धकर्मा दैवेन त्रयोविंशतिको गणः प्रेरितो जनयत् स्वाभिर्मात्राभिरधिपूरुषं परेण विशता स्वस्मिन् मात्रया विश्वसृग्गणः चुक्षोभान्योन्यमासाद्य यस्मिल्लोकाश्चराचराः हिरण्मयः स पुरुषः सहस्रपरिवत्सरान् आण्डकोश उवासाप्सु सर्वसत्त्वोपबृंहितः स वै विश्वसृजाङ्गर्भो देवकर्मात्मशक्तिमान् विबभाजात्मनात्मानमेकधा दशधा त्रिधा एष ह्यशेषसत्त्वानामात्मानं सह परमात्मनः आद्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्मः साधिदैवश्च साधिभूत इति त्रिधा विराट् प्राणो दशविध एकधा हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापितमधोक्षजः विराजमतपत्स्वेन तेजसैषां विवृत्तये अथ तस्याभितप्तस्य कतिचायतनानिह निरभिद्यन्त देवानां तानि मे गदतः शृणु तस्याग्निरास्यं निर्भिन्नं लोकपालो विशत्पदं वाचा स्वांसेन वक्तव्यं ययासौ प्रतिपद्यते निर्भिन्नं तालुवरुणो लोकपालो विशद्धरेः जिह्वयांशेन चरसं ययासौ प्रतिपद्यते निर्भिन्ने अश्विनौ नासे विष्णोराविशतां पदं घ्राणेनांशेन गन्धस्य प्रतिपत्तिर्यतो भवेत् निर्भिन्ने अक्षिणी त्वष्टा लोकपालो विशद्विभोः चक्षुषांशेन रूपाणां प्रतिपत्तिर्यतो भवेत् निर्भिन्नान्यस्य चर्माणि लोकपालो नीलो विशत् प्राणेनांशेन संस्पर्शं येनासौ प्रतिपद्यते कर्णावस्य विनिर्भिन्नो धिष्ण्यं स्वं विविशोर्दिशः श्रोत्रेणांशेन शब्दस्य सिद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्नां विविशोर्धिष्ण्यमोषधीः अंशेन रोमभिः कण्डुं यैरसौ प्रतिपद्यते मेढ्रं तस्य विनिर्भिन्नं स्वधिष्ण्यं क उपाविशत् रेतसांसेन येनासा वानन्दं प्रतिपद्यते गुदं पुंसो विनिर्भिन्नं मित्रो लोके स आविशत् पायुनांसेन येनासौ विसर्गं प्रतिपद्यते हस्तावस्य विनिर्भिन्ना विन्द्रः स्वर्पतिराविशत् वार्तायांसेन पुरुषो यया वृत्तिं प्रपद्यते पादावस्य विनिर्भिन्नौ लोकेशो विष्णुराविशत् गत्या स्वांसेन पुरुषो यया प्राप्यं प्रपद्यते बुद्धिं चास्य विनिर्भिन्नां वागीशोधिष्ण्यमाविशत् बोधेनांसेन बोद्धव्य प्रतिपत्तिर्यतो भवेत् हृदयं चास्य निर्भिन्नं चन्द्रमाधिष्ण्यमाविशत् मनसांसेन येनासौ विक्रियां प्रतिपद्यते आत्मानं चास्य निर्भिन्नमभिमानो विशत्पदं कर्मणांसेन येनासौ कर्तव्यं प्रतिपद्यते सत्वं चास्य विनिर्भिन्नं
महान्धिस्न्यमुपाविशत् चित्तेनांसेन येनासौ विज्ञानं प्रतिपद्यते शीर्ष्णोऽस्य द्योर्धरापद्भ्यां खङ्नाभेरुदपद्यत गुणानां वृत्तयो येषु प्रतीयन्ते सुरादयः आत्यन्तिकेन सत्त्वेन दिवं देवाः प्रपेदिरे धरां रजः स्वभावेन पनयो ये च ताननु कार्तीयेन स्वभावेन भगवन्नाभिमाश्रिताः उभयोरन्तरं व्योम ये रुद्रपार्षदाङ्गनाः मुखतो वर्तत ब्रह्मा पुरुषस्य कुरोद्वः यस्तून्मुखत्वाद्वर्णानां मुख्यो भूद्ब्राह्मणो गुरुः बाहुभ्यो वर्तत छत्रं क्षत्रियस्तदनुव्रतः यो जातस्त्रायते वर्णान् पौरुषः कण्टकक्षतात् विशो वर्तन्त तस्योर्वोर्लोकवृत्ते करिर्विभोः वैश्यस्तदुद्भवो वार्तां नृणां यः समवर्तयत् पद्भ्यां भगवतो जज्ञे शुश्रूषा धर्मसिद्धये तस्यां जातः पुरा शूद्रो यद्वृत्त्या तुष्यते हरिः एते वर्णाः स्वधर्मेण यजन्ते स्वगुरुं हरिं श्रद्धयात्मविशुद्ध्यर्थं यज्जाताः सहवृत्तिभिः एतच्छत्तरभगवतो दैवकर्मात्मरूपिणः कः श्रद्धयाध्यादुपाकर्तुं योगमायाबलोदयम् अथापि कीर्तयाम्यङ्ग यथामति यथा श्रुतम् कीर्तिं हरिः स्वां सत्कर्तुं गिरमन्याभिधासतीम् एकान्तलाभं वचसोऽनुपुंसां सुश्लोकमौलैर्गुणवादमाहुः श्रुतेश्च विद्वद्भिरुपाकृतायां कथासुधायामुपसम्प्रयोगम् आत्मनो वसितो वत्स महिमा कविनादिना संवत्सरसहस्रान्ते धिया योगविपक्वया अतो भगवतो माया मायिनामपि मोहिनी यत्स्वयं चात्मवर्त्मात्मा न वेद किमुता परे यतो प्राप्य न्यवर्तन्त वाचश्च मनसा सह अहं चान्य इमे देवास्तस्मै भगवते नमः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।